नमस्काराः। अद्य वैयाकरणभूषणसारस्य धात्वर्थप्रकरणे 11 पाठः। फेब्रवरी मासस्य 14 दिनाङ्कः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। धात्वर्थप्रकरणे भट्टोजीदीक्षितानां प्रथमकारिकायाः व्याख्यानम् अधीयमानमस्ति अस्माभिः। फलव्यापारयोर्धातुः आश्रयेतु तिङस्मृताः फले प्रधानं व्यापारः तिङर्थस्तु विशेषणम् इति कारिका। तत्र प्रथमपादेन फलव्यापारयोर्धातुः इत्यनेन धातुः फलस्य व्यापारस्य च वाचकः इति वैयाकरणसिद्धान्तः उच्यते। तत्र फलशब्देन विक्लित्यादि पारिभाषिकं फलं तद्धात्वर्थजन्यत्वे सति अथवा तद्धात्वर्थप्रयोज्यत्वे सति तद्धात्वर्थत्वं फलत्वम् इति परिभाषितं विक्लित्यादिकं विवक्ष्यते, न तु उद्देश्यमात्रम् इत्युक्तं। व्यापारश्च भावनापरनामकः साध्यत्वेन अभिधीयमाना क्रिया। क्रिया द्विविधा, साध्यक्रिया सिद्धक्रिया चेति। तत्र धातुना साध्यत्वेन रूपेण, साध्यत्वं नाम क्रियान्तराकाङ्क्षा अनुत्थापकत्वं साध्यत्वं। यत्र क्रियान्तरस्य आकाङ्क्षा नोदेति सा क्रिया साध्यक्रिया इत्युच्यते। तादृशी क्रिया एव धातुना उच्यते इति सिद्धान्तः। तदेव वाक्यपदीये गुणभूतैरवयवैः समूहः क्रमजन्मनां बुद्ध्या प्रकल्पिता भेदः क्रियेति व्यपदिश्यते इति कारिकया भर्तृहरिणा उक्तमस्ति। क्रिया नाम समूहः, अवान्तरक्रियाणां समूहः। कीदृशास्ते? क्रमजन्मनः, अर्थात् क्रमशः येषां व्यापाराणां जन्म सम्भवति तादृशानाम् अवान्तरव्यापाराणां समूहः। तत्र अवयवाः नाम प्रत्येकं व्यापारोऽपि गुणभूतः अथवा अप्रधानः। समूहस्यैव प्राधान्यं, तस्यैव क्रिया इति व्यवहारः। बुद्ध्या प्रकल्पिता भेदः, यद्यपि प्रत्येकम् अवान्तरक्रियायाः ज्ञानं भवति, तस्य च तत्तद्रूपेणैव वाचकत्वम् अङ्गीकृतं, तथापि बुद्ध्या अनुगमकस्य बुद्धिविशेषस्य सत्वात् एका क्रिया इति समूहे व्यवहारः क्रियते। आश्रये तु तिङस्मृताः, फलव्यापारयोः आश्रये तिङ् प्रत्ययाः शक्ताः, अर्थात् तिङ् प्रत्ययानाम् आश्रये शक्तिः। तत्र फलाश्रयः कर्म, व्यापाराश्रयः कर्ता, एवञ्च कर्तृकर्मणि तिङर्थः इत्यपि वैयाकरणसिद्धान्तः। फले प्रधानं व्यापारः, तत्र एतेषु सर्वेष्वर्थेषु उपस्थितेषु परस्परं सम्बन्धः कारिकायाः द्वितीयार्धेन उच्यते। फले प्रधानं व्यापारः, धातुना अर्थद्वये फलरूपे व्यापाररूपे च अर्थे उपस्थापिते फलनिरूपितप्राधान्यं व्यापारे अस्ति। व्यापारनिरूपितम् अप्राधान्यम् अथवा गौणत्वं फले विद्यते। फलं व्यापारे विशेषणम् अनुकूलत्वसम्बन्धेन, अत एव विक्लित्यनुकूलः व्यापारः, उत्तरदेशसंयोगानुकूलः व्यापारः इत्येवं फलं सर्वदा व्यापारे विशेषणत्वेन अनुकूलत्वसम्बन्धेन अन्वेति। तिङर्थस्तु विशेषणम्, तिङर्थः कर्तृकर्मणि इत्युक्तं, तेन सह संख्या कालश्चापि तिङर्थः। एते सर्वेप्यर्थाः विशेषणीभूताः गुणभूताः। तत्र कर्म फले विशेषणत्वेन अन्वेति। ओदनाश्रयिका विक्लित्तिः, गृहाश्रयिकः उत्तरदेशसंयोगः इत्यादि फले कर्म विशेषणत्वेन अन्वेति। कर्ता व्यापारे विशेषणत्वेन अन्वेति।
देवदत्ताश्रयः व्यापारः, मदाश्रयः व्यापारः इत्यादि। तिङर्थ संख्या तिङर्थे कर्तरि एव अन्वेति समानप्रत्ययोपात्तत्वात् इत्युच्यते। एतच्च अनुभवसिद्धं। संख्यायाः कर्तृन्वयः कर्मान्वयो वा अनुभवसिद्धः। तत्र तिङर्थसंख्यायाः तिङर्थकर्तरि एव अन्वयः लाघवात् इति नैयायिकमततिरस्कारपूर्वकं कौण्डभट्टः साधयति। तिङर्थकालस्तु धात्वर्थे व्यापारे विशेषणम्। तिङर्थकर्तृकर्मणोर्वा धात्वर्थफले वा कालस्य अन्वयः अनुभवविरुद्धः इत्यपि प्रदर्शितम्। एवञ्च तिङर्थस्तु विशेषणम् इति वस्तुतः पदार्थः वाक्यार्थः इत्युभयं निरूपितम्। तत्र अन्ते कः सिद्धान्तः? भावना एव प्रधानम्। एवञ्च सर्वेष्वर्थेषु उपस्थितेषु भावनायाः प्राधान्यं, तिङर्थभावनायाः न अपितु धात्वर्थभावनायाः प्राधान्यं वैयाकरणैः अङ्गीक्रियते। तदिदानीं साध्यते कौण्डभट्टेन। यद्यपि प्रकृतिप्रत्ययार्थयोः प्रत्ययार्थस्यैव प्राधान्यम् अन्यत्र दृष्टम्। सामान्यतः अयं नियमः सर्वत्र श्रूयते। प्रकृतिप्रत्ययौ सहार्थं ब्रूतः तत्र प्रत्ययार्थः प्रधानम्। यथा दाशरथिः, दशरथस्य अपत्यं दाशरथिः, तत्र दशरथ इति प्रातिपदिकस्य दशरथः अर्थः, इ इति प्रत्ययस्य पुत्रः अथवा अपत्यमित्यर्थः। यदा बहिर्भूतगुणे वा क्रियायां वा अन्वयः भवति, यथा दाशरथिः गच्छति, दाशरथिः सुन्दरः इत्यादि, तत्र प्रत्ययार्थस्य अपत्यस्यैव अन्वयः भवति, न तु दशरथस्य। अतः प्रत्ययार्थस्यैव प्राधान्यम्। एवमेव पाचकः इत्यादि कृदन्तेष्वपि इदमेव दृश्यते। अतः प्रायेण अयं नियमः अन्वेति प्रकृतिप्रत्ययार्थयोः प्रत्ययार्थस्यैव प्राधान्यम् इति। तथापि भावप्रधानमाख्यातं सत्त्वप्रधानानि नामानि इति निरुक्तात्। निरुक्ते यास्कमहर्षेः वचनं भावप्रधानम् आख्यातम्। तत्र आख्यातशब्देन धातुः गृह्यते। धातोः भावः अथवा क्रिया प्राधान्यम् आवहति। नामानि प्रातिपदिकेषु तु सत्त्वप्रधानानि, सत्त्वस्य द्रव्यस्य प्राधान्यम् इति यास्कमहर्षेः वचनप्रामाण्यात् भूवादिसूत्रस्थक्रियाप्राधान्यबोधकभाष्याच्च भाष्यवचनमप्यस्ति। भूवादयो धातवः इत्यत्र भाष्यकारोऽपि कथयति क्रियायाः प्राधान्यमिति। अतः धात्वर्थभावना प्राधान्यम् अध्यवसीयते। धात्वर्थस्य भावनायाः एव प्राधान्यम् अङ्गीकर्तव्यं, न तु प्रत्ययार्थस्य। तत्रैव अनुवर्तते वादः। अपि च आख्यातार्थप्राधान्ये तस्य देवदत्तादिभिः समम् अभेदान्मयात् प्रथमान्तस्य प्राधान्यापत्तिः। आख्यातार्थप्राधान्ये यदि आख्यातार्थः नाम तिङर्थः यदि प्रकृतिप्रत्ययोः प्रत्ययार्थस्य प्राधान्यम् इति यदि अङ्गीक्रियते, तर्हि किं भवति? देवदत्तादिभिः समम् अभेदान्वयात्। तिङर्थकर्तुः तिङर्थेन कर्ता उपस्थाप्यते, प्रथमान्तपदेनापि कर्ता उपस्थाप्यते, तत्र अभेदान्वयः इति दृष्टं। देवदत्तः पचति इत्युक्ते देवदत्ताभिन्नः यः कर्ता तदाश्रयः व्यापारः। देवदत्तस्य प्रथमान्तपदार्थस्य तिङर्थकर्तुश्च अभेदान्वयः दृश्यते। देवदत्तादिभिः समम् अभेदान्वयात्। तदा किं भवति? देवदत्तः पचति इत्युक्ते देवदत्ताभिन्नः कर्ता इति तिङ् प्रत्ययेन यः कर्ता उच्यते, देवदत्तशब्देन यः कर्ता उच्यते, उभयोः अभेदान्वयः दृश्यते। यदि धात्वर्थभावनायाः प्राधान्यम् अङ्गीक्रियते, तदा किं भवति? अयं कर्ता देवदत्ताभिन्नः यः कर्ता सः व्यापारे विशेषणत्वेन अन्वेति। देवदत्ताभिन्नकर्त्राश्रयः व्यापारः इति भावनाविशेष्यकः शाब्दबोधः सिद्ध्यति। स एव वैयाकरणानां मीमांसकानां च अभिमतं भावप्रधानमाख्यातम् इति निरुक्तवचनात्। यदि तु तिङर्थस्य प्राधान्यं स्वीक्रियते, तदा किं भवति? व्यापारवान् कर्ता इत्यस्ति, व्यापारवत् कर्तृभिन्नः देवदत्तः। कर्तुः देवदत्तस्य च अभेदान्वयः सिद्धः। यदि व्यापारः कर्तरि विशेषणत्वेन अन्वेति,
अर्थात कर्ता प्रधानः आख्यातार्थः नाम प्रत्ययार्थस्य प्राधान्यम् इत्युक्ते कर्तुः प्राधान्यं तस्य देवदत्तेन अन्वये व्यापारवत् विक्लित्यनुकूलव्यापारवत् कर्तृभिन्नः देवदत्तः इति प्रथमानन्तार्थमुख्यविशेषकः शाब्दबोधः सिद्ध्यति। यदि धात्वर्थ प्राधान्यम् अंगीक्रियते तर्हि व्यापार प्रधानः शाब्दबोधः यदि तु प्रत्ययार्थस्य प्राधान्यं तर्हि प्रथमान्तार्थ मुख्य विशेषकः शाब्दबोधः अंगीकर्तव्यः। तत्र कः क्लेशः? तथा च पश्यमृगो धावति इत्यत्र भाष्यसिद्धैकवाक्यता न स्यात्। पश्यमृगो धावति इति वाक्यम्। Okay. So what do you understand by the sentence Pashyamrugo dhavati? It's a fairly simple sentence. Kim uchyate tena? Pashyamrugaha dhavati. Kim drashtavyam tatra ityukte somebody is showing Pashyamrugo dhavati iti ukte kim darshayati? What is the vivaksha of the speak? Sorry? Pashyatu mrugaha dhavati iti. तत्र किं दर्शयितुम् इच्छति? दर्शनस्य कर्म किम्? What is the object? Kartuhu, always remember, kartuhu ipsitatamam karam. Mrigaha. Okay, yeah. Any other answers? Mrigaha. मृदुला यदि मृगः कर्म तदा द्वितीयविभक्त्यां भवितव्यं खलु? That is a different discussion. Yes, I mean, we'll talk about the vibhakti later. What is the vivaksha when somebody says, see how the deer is running, or see, I mean, the translation makes it very obvious, but yeah. The vivaksha when somebody says, okay, to see a deer, it is easy to say mrigam pashya, see the deer. When somebody says, see how the deer is running, pashya mrigo dhavati, that is what it means. It means the vivaksha is with the running, to see the running of the deer and not the deer itself. It is not, mriga is not vivakshita as the object. It is the mrigakartrakam dhavanam pashya. Okay, that is the intent of this sentence. Just to see the deer, whether if the running part is not intended, then you can say mrigam pashya. Simple, see the deer. If deer is the vivaksha, I mean, it could be for a child, say for my child who has never seen a deer, I could be showing the deer. But when somebody says pashya mrigo dhavati, the vivaksha there is to see the characteristic running of the deer, which is very special. It is not like how say a man would run. Okay. So vishishtasya dhavanasyaiva karmatvam vivakshyate atra. Okay. So that is the actual vivaksha. Now how do we analyze this sentence? Pashyamrugo dhavati. Is it one sentence or two sentences? Ekam vakyam uta vakyadvayam iti prashnaha. Because why the question? The bhashya siddha ekavakyata. Bhashye tu idam ekam vakyam iti svikriyate. किमर्थं क्लेशः? वाक्यं नाम किम्? एकतिङ् वाक्यम् इति वार्तिककारः यस्मिन् एकं तिङन्तं भवति तद् वाक्यम् इति वार्तिककारः वदति एकतिङ् वाक्यम्. So वैयाकरणमते एकतिङ् वाक्यम् इत्येव सिद्धान्तः, that in which there is a single तिङन्त. So anywhere you say, if you just say वृक्षः, we say वृक्षः अस्ति इति अस्तिक्रियायाः अध्याहारेण वाक्यत्वम् आपद्यते. सर्वत्र वाक्ये तिङन्तं विना वाक्यं न भवति. एकेन तिङन्तेन वाक्यं पूर्णं भवति. कारकान्विता क्रिया वाक्यम् इति वैयाकरणसम्मतं वाक्यलक्षणम्.
तर्हि वाक्ये एकं तिङन्तं भवेत्। अत्र तु किमस्ति, पश्य इति एकं तिङन्तम् अस्ति, धावति इति एकं तिङन्तम् अस्ति, कथमस्य एकवाक्यत्वम्? एतद् वाक्यम् एकं वाक्यं वा वाक्यद्वयं वा इति प्रश्नः। तत्र उच्यते एकतिङ्वाक्यम् इत्यस्य वाक्ये एकमेव तिङन्तं भवेत् इत्यर्थः न, एकतिङन्तप्रधानं वाक्यं, वाक्ये एकस्यैव तिङन्तस्य अर्थात् एकस्याः एव क्रियायाः प्राधान्यं भवेत् इत्यर्थः स्वीक्रियते। एकतिङ्वाक्यम् एकतिङन्तप्रधानम् अथवा एकक्रियाप्रधानं वाक्यम्। तथा च अत्र किमस्ति, दर्शनक्रिया एका, धावनक्रिया एका इति क्रियाद्वयमस्ति। तत्र दर्शनक्रिया प्रधाना, धावनक्रिया दर्शने विशेषणम्. So धावति is actually a visheshana to darshana. That is what the running is the intended karma for darshana. Okay. अतः मृगकर्तृकं धावनं, मृगः धावति इत्यत्र कर्ता, अतः मृगकर्तृकं धावनं। मृगो धावति इत्यस्य कः अर्थः? मृगकर्तृकं धावनं नाम धावनरूपः व्यापारः। तद्धावनरूपव्यापारः दर्शनक्रियायां विशेषणम्। अतः मृगकर्तृक धावनकर्मकं दर्शनम्। तत्र पश्य इत्यत्र मध्यमपुरुषात् त्वत्कर्तृकं दर्शनं, तच्च लोट्लकारे अस्ति, अतः प्रेरणाविषयीभूतं, दर्शनस्य प्रेरणा क्रियते। अतः मृगकर्तृक धावनकर्मकं प्रेरणाविषयीभूतं त्वत्कर्तृकं दर्शनम् इति एकक्रियाविशेषकः शाब्दबोधः अत्र अस्ति. So even though we hear two tingantas, the two tingantas or the two actions are not independent of each other. The main kriya is darshana, to see, and what is the object of darshana is another kriya, which is the dhavana kriya. एवं धावनक्रिया दर्शनक्रियायां विशेषणत्वेन अन्वेति। इत्थञ्च मृगकर्तृक धावनकर्मकं प्रेरणाविषयीभूतं त्वत्कर्तृकं दर्शनम् इति एकक्रियाविशेषकः शाब्दबोधः। अत एव भाष्ये अस्य एकवाक्यता अङ्गीक्रियते। इदम् एकमेव वाक्यं, there is only a single sentence, there are no two separate sentences. Two separate sentences mean there are two separate shabdabodhas. That is, you have to understand it without relation to each other. That is not happening here. Okay, so all three words are related to each other. Tatra mृगकर्तृकं धावनकर्मकं दर्शनम् इति अन्वयः भवति। इत्थञ्च एकवाक्यता अत्र भाष्येण महाभाष्येण महाभाष्यकारेण अङ्गीकृता। अतः एकवाक्यत्वम्। यदि प्रथमान्तार्थमुख्यविशेषकः शाब्दबोधः स्वीक्रियते पूर्वोक्तरीत्या, यदि आख्यातार्थस्य प्रकृतिप्रत्यययोः प्रत्ययार्थस्य प्राधान्यं तथा च आख्यातार्थस्य कर्तुः प्राधान्यं प्रथमान्तार्थमुख्यविशेषकः शाब्दबोधः, तर्हि अत्र एकवाक्यता न भवति। कुतो न भवति? प्रथमान्तमृगस्य धावनक्रियाविशेष्यस्य दृशिक्रियायां कर्मत्वापत्तौ द्वितीयापत्तेः। If you are saying प्रथमान्तमृग, यदि प्रथमान्तार्थ प्राधान्यं स्वीक्रियते तर्हि धावनक्रिया धावनरूपः व्यापारः मृगे विशेषणं, right? Just like पाकवत् व्यापारवत् कर्तृकः व्यापारवत् कर्तृभिन्नः देवदत्तः इति यथा स्वीक्रियते, तथा अत्रापि धावनं धावनव्यापारः प्रथमान्तार्थे मृगे विशेषणं भवति। धावनक्रियावान् मृगः अथवा धावनरूपव्यापारविशिष्टः मृगः इति मृगो धावति इत्यस्य शाब्दबोधः। So the part मृगो धावति will be interpreted as धावनक्रियावान् मृगः अथवा धावनविशिष्टः मृगः। Now if this मृग is now related to दर्शन, अस्य मृगस्य पुनः दर्शनक्रियायाम् अन्वये किं भवति? धावनविशिष्टमृग कर्मकं दर्शनम्. So then mriga becomes the karma to darshana, right? So if yadi mrigaha darshana kriyayam karma, tada dvitiya vibhaktihi syat. You will not have a sentence at all. Pashya mrigo dhavati iti vakyameva na syat.
प्रयोगे तु दृश्यते, प्रयोगे अस्ति इति कारणेनैव विश्लेषणं क्रियते। यदि प्रथमान्तार्थमुख्यविशेषकः शाब्दबोधः स्वीक्रियते तर्हि धावनक्रिया मृगे विशेषणं, स च मृगः दर्शने विशेषणं, धावनक्रिया विशिष्ट मृगकर्मकं दर्शनम् इति शाब्दबोधः। अयं शाब्दबोधः नेष्यते यतोहि मृगस्य कर्मत्वं न, किञ्च तथा सति पश्यमृगो धावति इति वाक्यमेव न स्यात्, द्वितीया विभक्तिः स्यात् इति आपत्तिः। न च एवम् अप्रथमा सामानाधिकरण्यात् शत्रुप्रसङ्गः, एवमपि द्वितीयायाः दुर्वारत्वेन पश्यमृगो धावति इति वाक्यस्यैव असम्भवापत्तेः। अत्र मध्ये अन्यः एकः वादः, लटः शत्रुशान च वप्रथमा समानाधिकरणे इति सूत्रम्। इदं सूत्रं शत्रुशानच् प्रत्यय विधायकं, पठन् लभमानः इति, पठन् इति परस्मैपदानां शत्रुप्रत्ययः, परस्मैपदीनां धातूनाम् आत्मनेपदीनां शानच् प्रत्ययः क्रियते। तत्र शत्रु शानच् इत्येतौ प्रत्ययौ लट् लकारस्य स्थाने भवतः, अत एव तेषां वर्तमानार्थकत्वं वर्तमानकृदन्तौ इत्युच्यते। पठन् लभमानः इति वर्तमानकृदन्तौ, तत्र शत्रुप्रत्ययः शानच् प्रत्ययः च लट् लकारस्य स्थाने आदेशत्वेन क्रियते, अत एव वर्तमानार्थत्वम्। तस्मिन् सूत्रे अप्रथमा समानाधिकरणे इति padamasti, which means actually very technically according to Panini, the Shatru and Shanach are used when there is Samanadhikaranya with a word which is not in Prathama Vibhakti. Okay, so there are several, that is why they say Pathan asti is not right. Pathantam balakam pashya, pathata balakena kritam, pathate balakaya dehi. So there is Samanadhikaranya in other vibhaktis is seen. Kintu balakaha pathan asti iti prathama Samanadhikaranye prayogaha anena sadhayitum dushakaha. Okay, so it is actually difficult according to Paninian rules to support, defend prayogas like balakaha pathan asti athava aham likhan asmi, whatever. So there are several ways in which they try, which is not relevant right now. But the sutra says aprathama samanadhikarane. Idanim kim jatam tatra dhavati ityasti धावनकर्तृकः मृगः इति, तत्र अप्रथमा सामानाधिकरण्यं यदि द्वितीया विभक्तिः भवति, यदि मृगपदात् द्वितीया विभक्तिः भवति, तेन धावति इत्यत्र तिङ् प्रत्ययोपात्तस्य कर्तुः समानाधिकरण्यं, तिङ् प्रत्ययेन कर्ता उच्यते, मृगशब्देनापि कर्ता उच्यते। यदि मृगपदात् द्वितीया विभक्तिः अङ्गीक्रियते तर्हि तेन समानाधिकरण्यम् अप्रथमा समानाधिकरण्यम् अस्ति। तथा च लटशत्रुशानचौ इत्यनेन शत्रुप्रत्ययः स्यात् इति मध्ये वदति, शत्रुप्रत्ययः नास्ति, अतः अत्र द्वितीया विभक्तिः न भवति इति केनचित् उच्यते। अतः द्वितीया न भवति। यदि द्वितीया विभक्तिः स्यात् तर्हि अप्रथमा सामानाधिकरण्यात् शत्रुप्रत्ययः स्यात्, शत्रुप्रत्ययः नास्ति अतः द्वितीया न भवति इति चेत् न च एवम् अप्रथमा सामानाधिकरण्यात् शत्रुप्रसङ्गः, एवमपि द्वितीयायाः दुर्वारत्वेन शत्रुप्रत्ययः भवेत् इति कारणेन द्वितीया विभक्तिः न भवति इति वक्तुं न शक्यते। शत्रुप्रत्ययः द्वितीया विभक्तेः प्रतिबन्धकः न। यथा पठन्तं बालकं पश्य इति भवति तथा शत्रन्तादेव द्वितीया विभक्तिः भवति, धावन्तं मृगं पश्य इति वाक्यं भवति। यदि मृगपदस्य धावनकर्तुः च अप्रथमा सामानाधिकरण्यम् इष्यते तर्हि शत्रुप्रत्ययः अपि भवति, शत्रुप्रत्ययान्तात् द्वितीया भवति। एवञ्च धावन्तं मृगं पश्य इति वाक्यमेव साधु इति भवति, पश्यमृगो धावति इति वाक्यस्यैव साधुत्वं न स्यात्। एवमपि द्वितीयायाः दुर्वारत्वेन पश्यमृगो धावति इति वाक्यस्यैव असम्भवापत्तेः। So if we accept Prathamantartha Mukhya Visheshaka Shabdabodha,
पश्यमृगो धावति इति वाक्यमेव न भवति, तस्य एकवाक्यता वा भिन्नवाक्यता वा इति विचारस्तु दूरे। एवञ्च भाष्ये प्रतिपादिता एकवाक्यता न सिद्ध्यति प्रथमान्तार्थ मुख्यविशेषक शाब्दबोधे। अन्यदेकं समाधानम् उच्यते अत्र, न च पश्य इत्यत्र तम् इति कर्म अध्याहार्यम्। अस्तु, पश्य मृगो धावति इत्यस्ति, मृगो धावति, तम् पश्य इति तच्छब्दस्य अध्याहारं कुर्मः इति एकं समाधानं। न च पश्य इत्यत्र तम् इति कर्म अध्याहार्यम्, कर्म न अध्याहार्यम् इत्यन्वयः। किमर्थं? वाक्यभेदप्रसङ्गात्। एवं सति द्वौ वाक्यौ, मृगः धावति इति एकं वाक्यं, तं पश्य इति द्वितीयं वाक्यं, वाक्यद्वयं भवति, एकवाक्यता तु न सिद्ध्यति। उत्कट धावनक्रिया विशेषस्यैव दर्शनकर्मतया अन्वयस्य प्रतिपिपादयिषितत्वात्। प्रतिपादयितुम् इच्छा, प्रतिपिपादयिषा तदस्ति इति भूतकाले प्रतिपिपादयिषितं तत्वात् अध्याहारे अनन्वयापत्तिः। So this is the key point. What is the vivaksha? Vivaksha kim? Utkata dhavanakriya visheshasya darshanakарmataya अन्वयः. That is what is intended by the sentence. The kriya vishesha, the special act of running, is intended as the object of seeing, not the mriga. मृगकर्तृकस्य धावनस्यैव कर्मत्वम् इष्यते, न तु केवलस्य मृगस्य। अतः पश्य मृगो धावति इत्यत्र का विवक्षा? मृगं पश्य इत्यत्र या विवक्षा सा न। मृगं पश्य इति वाक्यं भवितुमर्हति, तत्र विवक्षा भिन्ना। मृगस्य विलक्षणं यत् उत्कटधावनं तदेव कर्मत्वेन विवक्षितम्। अतः तम् इति अध्याहारे तत् शब्देन किं बोध्यते? मृगः एव बोध्यते। अतः तत्पदबोधस्य मृगस्यैव दर्शनक्रियायाम् अन्वयः भवति। मृगकर्मकं दर्शनम् इत्येव बोधः स्यात्, न तु धावनकर्मकं दर्शनम् इति। अतः पश्यमृगो धावति इत्यत्र भाष्येण एकवाक्यता प्रतिपादिता। तेन किं ज्ञायते? तत्र धात्वर्थ मुख्यविशेषकः शाब्दबोधः। मृगः पश्य धावति इत्यत्र कः बोधः? मृगकर्तृकं धावनं। तस्य इदानीं दर्शनक्रियायां कर्मत्वेन अन्वये मृगकर्तृक धावनकर्मकं दर्शनम् इति एकवाक्यता सिद्ध्यति। कदा सिद्ध्यति? धात्वर्थभावनायाः प्राधान्ये अङ्गीकृते एव सिद्ध्यति, न तु प्रथमान्तार्थस्य प्राधान्ये अङ्गीकृते। अतः धात्वर्थभावनायाः एव प्राधान्यम् अङ्गीकर्तव्यम्। एवञ्च भावनाप्रकारकबोधे प्रथमान्त, अत्र टङ्कणदोषः अस्ति, प्रथमान्तपदजन्योपस्थितिः कारणम् इति नैयायिकोक्तं नादरणीयम्। This is what the Nayyayika say. The Nayyayika Siddhanta is भावना प्रकारक बोधे। प्रकारः नाम अप्रधानः अथवा विशेषणीभूतः। All these words are synonymously used. प्रकार, प्रकारभूत, गुणभूत, विशेषणीभूत, अप्रधान, all these are synonyms. They all mean that it is subsidiary or secondary. Okay. भावना प्रकारक बोधे, यत्र भावना विशेषणत्वेन अन्वेति, तादृशबोधे प्रथमान्तपदजन्योपस्थितिः कारणम्। अर्थात् प्रथमान्तार्थे कर्तरि भावना विशेषणत्वेन अन्वेति इति नैयायिकोक्तं नादरणीयम्। किन्तु तर्हि किं वक्तव्यम्? आख्यातार्थ कर्तृप्रकारकबोधे। आख्यातार्थः नाम तिङर्थः कर्ता विशेषणी भवति। कुत्र? धातुजन्योपस्थितिः भावनात्वावच्छिन्न विषयतया हेतुः। सो तिङर्थकर्ता प्रकारः, कुत्र प्रकारः? धात्वर्थे, धातुजन्योपस्थितिः। तत्रापि धात्वर्थे कुत्र? फले अथवा व्यापारे इति चेत् भावनात्वावच्छिन्न विषयतया हेतुः। आख्यातार्थ कर्तृप्रकारकबोधे कर्ता
भावनायां विशेषणम् इत्यर्थः। आख्यातार्थकर्तृप्रकारकबोधे धातुजन्योपस्थितिः भावनात्वावच्छिन्नविषयतया हेतुः इति कार्यकारणभावो द्रष्टव्यः. So in case of Vaiyakarana, the Karyakarana is reverse. So the Nayayika say भावना प्रकारक बोधे भावना विशेषणत्वेन अन्वेति प्रथमान्त पदजन्योपस्थितिः हेतुः। अर्थात् प्रथमान्त पदं यत्र अस्ति देवदत्तः इति तस्मिन् भावना प्रकारत्वेन विशेषणत्वेन अन्वेति। पाकानुकूल व्यापारवान् देवदत्तः इति बोधः प्रथमान्तार्थ मुख्यविशेषकः बोधः। किन्तु तत् नाद्रियते। कुतो नाद्रियते? पश्यमृगो धावति इत्यत्र वाक्यभेदप्रसङ्गात् अथवा वाक्यस्यैव असाधुत्वापत्तेः। तर्हि किं वक्तव्यम्? आख्यातार्थकर्तृप्रकारकबोधे आख्यातार्थः तिङर्थः कर्ता, सः कर्ता विशेषणत्वेन प्रकारत्वेन अन्वेति। कुत्र? धातुजन्योपस्थितिः धात्वर्थे अन्वेति। तत्रापि कुत्र धात्वर्थे? भावनात्वावच्छिन्न विषयतया भावनारूपे धात्वर्थे कर्ता विशेषणत्वेन अन्वेति इति कार्यकारणभावो द्रष्टव्यः। भावना प्रकारकबोधं प्रति तु अत्र तु किं जातं? भावना प्रधाना। So in this case, if you are accepting this कार्यकारण भाव, तत्र भावनायाः प्राधान्यं सामान्यतः तिङन्तस्थले भावनायाः प्राधान्यम् इति अङ्गीकृतम्। तर्हि भावना प्रकारक शब्दबोधः कुत्र भवति? Where will भावना work as a विशेषण and not प्रधाना? कृज्जन्योपस्थितिवत्। यथा पाचकः देवदत्तः इत्यस्ति, तत्र कृदन्तेन यत्र भावना उपस्थाप्यते तत्र भावनायाः प्राधान्यं न भवति, गौणत्वमेव भवति। अतः पाकानुकूल व्यापारवान् देवदत्तः इति कृदन्तस्थले पाचकः देवदत्तः इत्यत्र पाकानुकूल व्यापाराश्रय कर्तृभिन्नः देवदत्तः। व्यापाराश्रयः कर्ता इत्यत्र भावना प्रकारीभूता, कर्ता प्रधानः। अतः भावना प्रकारकबोधं प्रति कृज्जन्योपस्थितिः हेतुः। कृदन्तेन यत्र भावना उपस्थाप्यते तत्र तस्याः अप्राधान्यं तद्वत् सिमिलर्ली धात्वर्थ भावनोपस्थितिरपि हेतुः। In such sentences पश्यमृगो धावति इत्यत्र धावति इति तिङन्तेन या भावना उपस्थाप्यते सा प्रकारभूता. So here the dhavana kriya is not pradhana, it is visheshana. एवञ्च धात्वर्थ भावनोपस्थितिः अपि हेतुः। उभयम् अङ्गीकरणीयम्। अर्थात् व्यापारस्य विशेषणत्वं कुत्र भवति? तिङन्तस्थले। सामान्यतः तिङन्तस्थले व्यापारस्य विशेष्यत्वमेव, किन्तु विशेषणत्वं कृदन्तस्थले कर्तरि विशेषणं भवति। कदाचित् in special instances, not always, अन्यधात्वर्थ भावनोपस्थिति स्थले where a different kriya is present in the same sentence as given by a dhatu, अन्यधात्वर्थ भावनोपस्थिति स्थले भावनायाः विशेषणं यथा पश्यमृगो धावति. So in the same sentence, if there are two tingantas, the bhavana of one will be prakara to the bhavana of the other. तत्रापि भावना मुख्य विशेषकः शब्दबोधः, भावना प्रकारकोऽपि शब्दबोधः. There the bhavana of one of them is pradhana and the other is gauna. यथा पश्यमृगो धावति, पचति भवति इति प्रयोगः. This also we saw. पचति भवति पाकक्रिया भवति अथवा पाकव्यापारस्य सत्ता एव बोध्यते. तत्र पचति क्रिया भवति क्रियायां विशेषणम्. Okay, so the भावना पाकानुकूलः व्यापारः इति पचति इत्यस्य पाकानुकूलः व्यापारः, तस्य सत्तायां भवति इति सत्ताक्रियायां कर्तृत्वेन अन्वयः. अतः पाकानुकूल व्यापार कर्तृका सत्ता इति भावनायाः अन्यस्यां भावनायां प्रकारत्वेन अन्वयः अपि संभवति. भावना प्रकारक बोधं प्रति तु कृज्जन्योपस्थितिवत् धात्वर्थ भावनोपस्थितिरपि हेतुः. पश्यमृगो धावति पचति भवति इत्याद्यनुरोधात्
iti dik. Okay, so this iti dik, this phrase is again used generally when winding down long arguments in the Shastra. Iti dik anaya disha vadaha netavyah. It does not mean this is the end. It means, okay, I am stopping here. So if there are further arguments, they can be taken in the same direction. Okay, so it usually signals the end of one long drawn argument. In most of the Shastra texts, they use this iti dik. So this is the direction in which it has to be taken. Ityarthaha. Esha dik ityarthaha. But it usually signals the conclusion of a long drawn argument in the Shastra Grantha. Okay, so you'll see this in all Bhashya, or most of the texts use this phrase. Okay. Evancha. So this actually, so we are coming to the end of the first Karika. Phalavyaparayor dhatuh ashrayetu tingasmritaha phale pradhanam vyaparaha tingarthastu visheshanam. So we have examined all parts of the Karika and we have arrived at the final Siddhanta, which is Dhatvartha Vyapara Mukhya Visheshakaha Shabdabodhaha. So that is the Siddhanta according to Vaiyakarana's. इदानीं कथं शाब्दबोधः इति कानिचन उदाहरणानि दर्शयति. एवञ्च पचति इत्यत्र एकाश्रयिका पाकानुकूला भावना इति बोधः. So it is in short. So if you can use bhavana. So normally Vaiyakaranas use vyapara. Okay, I mean both of them there is no difference. So ekatva sankhya vachinna kartrashrayah पाकानुकूलः. पाकशब्देन अत्र विक्लित्तिः उच्यते. विक्लित्त्यनुकूलः व्यापारः इति शाब्दबोधः. पचति इति कर्तरिप्रयोगे. कर्ता उच्यते तिङ् प्रत्ययेन. पच्यते इत्यत्र एकत्वसङ्ख्यावच्छिन्न कर्माश्रया या विक्लित्तिः. यत्र कर्मणि प्रयोगः तत्र संख्या कर्मणि अन्वेति. तिङर्थः कर्म, संख्या कर्मणि अन्वेति, कर्म फले अन्वेति. एकाश्रयिका या विक्लित्तिः अर्थात एकत्व संख्यावच्छिन्न कर्माश्रयिका या विक्लित्तिः तदनुकूलः व्यापारः अथवा तदनुकूला भावना इति बोधः. अतः कर्तृस्थले कर्मस्थले उभयत्रापि व्यापार मुख्य विशेष्यक शाब्दबोधः एव अंगीक्रियते. कर्तृप्रत्यय समभिव्याहारे तथा कर्म प्रत्यय समभिव्याहारे. देवदत्तादि पद प्रयोगे तु सो केवलं पचति पच्यते इति प्रयोगे एव कर्तुः कर्मणः प्रतीतिः भवति. स च कर्ता व्यापारे विशेषणत्वेन अन्वेति, कर्म फले विशेषणत्वेन अन्वेति. कालस्यापि बोधः अस्ति. वर्तमानकालिकः व्यापारः इति अत्र न प्रदर्श्यते. So the one he tells is not the complete shabda bodha, it is an indicative one. So vartamana kalatvam tu asti, na kenapi vipratipattih darshyate. Nobody will debate that portion and that is why he does not specify it. But the complete shabda bodha is what we practiced earlier. Okay, it will include all sankhya, karta, kala, everything. देवदत्तादि पद प्रयोगे तु यत्र कर्तुः कर्मणः वा विशिष्य निर्देशः क्रियते तत्र तु आख्यातार्थकर्त्रादिभिः तदर्थस्य अभेदान्वयः. So the karta or karma is already given by the ting pratyaya itself. The specification of the karta or karma is done by the prathamanta pada abhedanvayah. देवदत्तः पचति इत्युक्ते एकत्व संख्यावच्छिन्न देवदत्ताभिन्न कर्त्राश्रयः. कर्ता देवदत्तः कर्तरि अभेद संबंधेन अन्वेति. पाकानुकूलः व्यापारः. ओदनः पच्यते एकत्व संख्यावच्छिन्न ओदनाभिन्न कर्माश्रय. अत्र ओदनः कर्मणि अभेदेन अन्वेति. या विक्लित्तिः तदनुकूलः व्यापारः इति शाब्दबोधः. देवदत्तादिपद प्रयोगे तु आख्यातार्थकर्त्रादिभिः तदर्थस्य अभेदान्वयः. घटो नश्यति इत्यत्रापि घटाभिन्नाश्रयकः
नाशानुकूलः व्यापारः इति बोधः. Okay, now he takes very briefly, he takes some debatable cases. Okay. He does not go into detail here. The details will come again later. But now an example like घटः नश्यति इत्यस्ति. तत्र वस्तुतः केचन नैयायिकाः वदन्ति तत्र केवलं फलं बोध्यते, नाशः डिस्ट्रक्शन इति फलमेव बोध्यते, तत्र व्यापारस्य बोधः नास्ति इति केषाञ्चन नैयायिकानां मतम्. किन्तु उभयमप्यस्ति इति प्रदर्श्यते. घटो नश्यति इत्यत्रापि घटाभिन्नाश्रयकः, घटः कर्तरि अभेदेन अन्वेति, घटाभिन्नकर्त्राश्रयकः, नाशानुकूलः व्यापारः, तत्र नाशः फलं, तदनुकूलः व्यापारः इत्येव बोधः. एकत्वसङ्ख्यावच्छिन्न घटाभिन्नकर्त्राश्रयकः, नाशानुकूलः व्यापारः. कीदृशः व्यापारः? वाट् इस् द व्यापार इन् नश्यति? घटः नश्यति. Okay, it is difficult to translate this exactly into English. Okay, it is not the pot is destroyed. Okay, so when you are saying the pot is destroyed by something, you are implying that the ghata is the karma. This is not karma. Okay. It undergoes destruction, or I mean it is difficult to translate. Okay. So घटः नश्यति इत्यस्ति. तत्र कथं घटस्य कर्तृत्वम् अस्ति, नाशरूपव्यापारे कर्तृत्वम् अस्ति. कः सः व्यापारः इति? स च व्यापारः प्रतियोगित्वविशिष्ट नाशसामग्री समवधानम्. So प्रतियोगी, प्रतियोगी is a standard term used in न्याय शास्त्र. यस्य अभावः उच्यते सः प्रतियोगी. So अभाव is absence. कस्य अभावः? यत्र घटाभावः, घटस्य नाशः इत्युक्ते घटाभावः. घटाभावे घटः प्रतियोगी, पटाभावे पटः प्रतियोगी. प्रतियोगित्व विशिष्टं, प्रतियोगित्वं नाम घटत्वं. घटत्व विशिष्टा नाश सामग्री. So the nasha samagri associated with ghata, what is it? Ghate danda praharadi rupa. How is the ghata destroyed? By, say, somebody hits it with a stick. Now घटे दण्डप्रहारादिरूपाय नाशसामग्री तस्याः समवधानं नाम सत्ता अथवा विद्यमानता एव व्यापारः. So the vyapara here, he says, is having the action of being associated with a nashasamagri specific to the pratiyogi, which is ghata. अतः घटत्व विशिष्ट नाशसामग्री समवधानमेव तत्र व्यापारः. अतएव, that is why, तस्यां सत्यां अर्थात सामग्र्यां सत्यां, when that particular association with something like dandaprahara is present, तस्यां सत्यां, तस्याः वर्तमानत्वे नश्यति इति प्रयोगः. तदत्यये, when that association is completed, when the vyapara or action is completed, ghato nashtaha iti bhutakalika prayogaha. Tad bhavitve. So when we assume or we are indicating a future presence of or future association with such samagri, nangshyati iti prayogaha. Ataeva nashyati nashtaha nangshyati iti kalatraye prayogaha. Kalasya vyapare visheshanam. अर्थात व्यापारः यत्र अस्ति तत्रैव कालस्य भानं भवति. यदि व्यापारः नास्ति, if according to Naiyayikas there is only phala, there is nasha, which is abhava, ghatabhava, you cannot make prayogas like nashyati, nangshyati or anashyat. So traikalikah prayogah na siddhyati. अतः तत्रापि नाशः तदनुकूल व्यापारः उभयं वर्तते. देवदत्तः जानाति इच्छति इत्यादौ च. So these are again problematic kriyas. So janati, it is very difficult to separate what is the phala and what is the vyapara. That is the problem with all these cases, whether you say nashyati or janati ichhati or plain asti bhavati. The problem is that we do not have the distinct separation between phala and vyapara. That is why
we usually have pachati as the initial example because it is one of the few verbs where it is very easy to see distinctly the phala or vikliti, the being cooked, and vyapara, the action which facilitates that cooking. Okay, so very distinct phala and vyapara is seen in pachati. That is why all Vyakaranas take pachati as the principal example for their this. Okay, that does not mean they do not think about these problematic verbs. So they are thought of, but in the later stages. Devadattaha janati इच्छति इत्यादौ च देवदत्ताभिन्नाश्रयकः ज्ञानेच्छाद्यनुकूलः वर्तमानः व्यापारः इति बोधः एकत्वसङ्ख्यावच्छिन्न देवदत्ताभिन्नकर्त्राश्रयः ज्ञानानुकूलः व्यापारः a vyapara which facilitates jnana, knowledge. What is the vyapara? How do you see any action in saying okay Devadatta knows this? You can see the phala which is the jnana. Kaha vyaparaha tatra sacha antataha ashrayata eva iti ritya uhyam. So the vyapara is actually avasthana. It is just being the holding that knowledge. Okay. So ashrayata jnanasya ashrayata सम्बन्धेन व्यापारः आत्ममनस्संयोगः इत्येव अङ्गीक्रियते. So if you go further into commentaries or into other texts, they say ज्ञानम् इच्छा इत्यादिषु कः व्यापारः, what is the व्यापार? आत्ममनस्संयोगः, आत्मनः मनसा संयोगः एव व्यापारः, स च इन्द्रियप्रत्यक्षः न. So you cannot see that vyapara through our senses, but it is still there because tadvina jnanasya va ichchayaha va sambhavah nasti ityatah atmamanasanyoga rupaha vyaparaha sarvatra bodhyate atah tatrapi phalasya vyaparasya ubhayoho darshanam asti iti ritya uhyam. So other cases have to be guessed similarly. Iti अस्याः कारिकायाः व्याख्यानं भूषणसारे समाप्यते. So next karikas he will deal with in the next bhaga of Dhatvartha Prakarana. As we have seen, there are 22 karikas in the Prakarana. You don't have to worry. This is the longest. The first karika is the longest. The other karikas are not so long drawn. But I mean, some of them have lots of this. Any questions? Prashnas santi va? Atra kashchit prashnah. Can you suggest any commentary for students to follow? I think as I mentioned in the initial classes, there are several commentaries for Bhushanasara. Okay. Even though it is a relatively later text, hardly 300 years old, there are lots of commentaries for the text because it is one of the few texts which made the Artika Vicharas accessible to modern Vyakaranas. Okay. But most of the commentaries are fairly complicated, whether you go by the ancient ones or the modern ones. By modern, I mean those composed in the last century, which is the 20th century.
So even before that, there were several commentaries. So if I think it was in the first class, we saw there are several commentaries. The most popular commentaries are the ones which are in print. So that is again a issue because there are some commentaries are not in print. Okay. I mean, you don't get printed versions of those. So the most popular commentaries are the ones this Prabha and Darpana. Okay, so Darpana by Harivallabha Shastri and Prabha by Balakrishna Pancholi. These two, there is one very popular edition with these two commentaries. Darpana is a predominantly Tarka or Nayayika styled commentary, which is very difficult to understand unless you have a very good grounding in Tarka Shastra. Prabha is better, but even that in many cases is the main issue with commentaries is they don't these commentaries don't discuss only the meaning. I mean, they are not like, say, if you take Mallinatha's Vyakhyana to Kalidasa's Kavya, he says, Namulam likhyate kinchit nanapekshitam uchyate. So there are both cases. He says, I will not let anything amula, and also anapekshitam nochyate iti. But the Shastra commentaries are not like that. I mean, they go in detail onto, I mean, they even try to criticize other commentaries, whether the other commentaries are right or wrong. They go into Vaiyakarana Bhushana, and they're actually much more detailed than what can be followed by a beginner in the text. I'm not saying they are not required, definitely, but for a beginner, they might be difficult to follow. Okay, so that is why, I mean, my gurus used to say, and I also say, when you're reading a text for the first time, a Shastra text for the first time, better not get into the commentaries. Okay, so especially when you have a teacher, how much or what they say is what you can take in at that time. So for the first reading for any Shastra text, it is very difficult to read and understand a commentary. Okay. So despite that, of these commentaries, my personal recommendation would be Tattvadarshini by Peri Suryanarayana Shastri, but it is again out of print and not available. What I have, the notes which I have made are mostly based on Tattvadarshini. For you to follow, the best book actually would be the notes by Rashtriya Samskrita Samsthan. Okay. The Rashtriya Samskrita Samsthan has a Mukta Swadhyaya Pitha, that is their distance education limb. They have published notes for, that is, self-learning or distance learning material for their syllabus. That syllabus also has Bhushanasara. Okay, it is not that of the Vidyapitha. The RSVP in Tirupati gives only the moola of the text, which is anyway useless. But the Rashtriya Sanskrit Samsthan has notes which are very useful, actually, fairly well written by scholars, and fairly good enough for understanding this one. So at this stage, yes, that is the best bet. Okay, they have a set of 5 or 6 books for each one. So for this, actually, the Dhatvartha Prakarana is there in the first volume of the notes of Bhushanasara. That is the best book at this stage, definitely. That is the best, because they give very good summary and also the Moola Grantha and required explanations to the correct level. Okay. Okay. So there were some other questions. Could ekavakyata mean anekasya vakyasya ekashabdabodhaha? No. Ekavakyata means it's a single sentence. See, what is ekavakya means? All the words within that are related to each other and there is a single visheshya. If you have two vakyas, there will be two visheshyas. If the two visheshyas are independent, that is, one cannot relate it to the other as a visheshana, then they are two separate words, two separate sentences, which means two separate shabda bodha. Ekavakyata means it is a single sentence. Well, finally, all converge with only one thing as pradhana. Okay. Yes, Sudha. Yeah, this is exactly what I was asking. You answered.
Thanks. Yeah. So ekavakyata means a single sentence only. Okay. Next, how can we find the phala of dhatus like patha dhatu or kru dhatu or anything? So that is again, there is no book which generally gives the phala. So it is contextually they mention sometimes. Say for example, pachati vikliti is mentioned other cases. So there are some dhatus for which we know. I'm actually trying to collect. I was talking to some of my friends, so if I get it, I'll let you know. Otherwise, there is no single source from which you can get, the phala and this separately. There are cases where using the dhatu patha we can find the phala sometimes. I mean, the artha is generally indicated as the phala, but what they do in many cases is they use a kridanta form of it as the phala. Say for example, if there is pachati, they say pakanukulaha vyaparaha, where paka is the phala. Okay, so what is that paka? It doesn't actually specify what it is. Pakanukulaha vyaparaha is good as a shabda bodha. That paka is nothing but vikliti. Okay. So like that we can do for all gamananukulaha vyaparaha or karananukulaha. What exactly is that? It is not available in a single source. No. As we keep reading different texts, we can find them out. Any other questions? फणिभाषितभाष्याब्धे शब्दकौस्तुभ उद्धृतः तत्र निर्णीत एवार्थः संक्षेपेणेह कथ्यते फलव्यापारयोर्धातुः आश्रयेतु तिङस्मृताः फले प्रधानं व्यापारस्तिङर्थस्तु विशेषणं फलव्यापारयोस्तत्र फले तङ्यक्षिणादयः व्यापारे शप्ष्णमाद्यास्तु द्योतयन्त्याश्रयान्वयम् उत्सर्गोऽयं कर्मकर्तृविषयादौ विपर्ययात् तस्माद्यथोचितं ज्ञेयं द्योतकत्वं यथागमं व्यापारो भावना सैवोत्पादना सैव च क्रिया कृन्यो कर्मकतापत्तेर्न हि यत्नोऽर्थ इष्यते किन्तु उत्पादनमेवातः कर्मवत्स्याद्यगाद्यपि कर्मकर्तर्यन्यथा तु न भवेत् तदृशेरिव निर्वर्त्ये च विकार्ये च कर्मवद्भाव इष्यते न तु प्राप्ये कर्मणीति सिद्धान्तोऽत्र व्यवस्थितः तस्मात् करोतिर्धातोः स्याद्व्याख्यानन्नत्वसौतिङां पक्ववान् कृतवान् पाकं किं कृतं पक्वमित्यपि किं कार्यं पचनीयं चेत्यादि दृष्टं हि कृत्स्वपि किञ्च क्रियावाचकतां विना धातुत्वमेव न सर्वनामाव्ययादीनां यावादीनां प्रसङ्गतः न हि तत्पाठमात्रेण युक्तमित्याकरे स्फुटं धात्वर्थत्वं क्रियात्वं चेद् धातुत्वं च क्रियार्थता अन्योन्यसंशयस्पष्टस्तस्मादस्तु यथाकरम् अस्त्यादावपि धर्म्यंशे भाव्येस्त्येव हि भावना अन्यत्राशेषभावात्तु सा तथा न प्रकाशते फलव्यापारयोरेकनिष्ठतायामकर्मकः धातुस्तयोर्धर्मिभेदे सकर्मक उदाहृतः आख्यातशब्दे भागाभ्यां साध्यसाधनरूपता प्रकल्पिता यथा शास्त्रे सघन्यादिष्वपि क्रमः साध्यत्वेन क्रिया तत्र धातुरूपनिबन्धना सिद्धभावस्तु यस्तस्याः सघन्यादिनिबन्धनः सम्बोधनान्तं कृत्वोऽर्थाः कारकं प्रथमोऽवतिः धातुसम्बन्धाधिकारनिष्पन्नमसमस्तनञ् तथा यस्य च भावेन षष्ठी चेत्युदितं द्वयं साधुत्वमष्टकस्यास्य क्रियैवावधार्यताम् यदि पक्षेऽपि वत्यर्थः कारकञ्चनन्यादिषु अन्वेति त्यज्यतां तर्हि चतुर्थ्या स्पृहि कल्पना अविग्रहागतादिस्था यथा ग्रामादिकर्मभिः क्रिया सम्बध्यते तद्वत् कृतपूर्व्यादिषु स्थिता कृत्वोऽर्थाः क्त्वातु मुन्वत्स्युरिति चेत् सन्ति हि क्वचित् अतिप्रसङ्गो नोद्भाव्योऽभिधानस्य समाश्रयात् भेद्यभेदकसम्बन्धोपाधिभेदनिबन्धनं साधुत्वं तदभावेऽपि बोधो नेह निवार्यते श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते. We'll stop here. Next class is again on next Tuesday. I'm going out of town, so I will not be able to take the class on Thursday. So next class is on next Tuesday, which is
21st. धन्यवादः.